श्रीगजाननस्तोत्र देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्न जगत सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः। मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। पिता पराशरस्तस्य माता वै वत्सला प्रभोः। शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः। ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं। मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्दधे ततः। कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ। अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा। दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम्। एतत्ते कथितं सर्वं गजासुरवधाश्रितं। चरितं गणनाथस्य सर्वपापहरं शुभं। यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय
स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्न जगत्सन्तोषमेष्यति। स्वाहा स्वदायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः। मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। पिता पराशरस्तस्य माता वै वत्सला प्रभोः। शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः। ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं। मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः। कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ। अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा। दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम्। एतत्ते कथितं सर्वं गजासुरवधाश्रितं। चरितं गणनाथस्य सर्वपापहरं शुभं। यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं
केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम् योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च
देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न
जगत संतोषमेष्यति स्वाहा स्वधायुतं पूर्ण स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम् योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत संतोषमेष्यति स्वाहा स्वधायुतं पूर्ण स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः
मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः
एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्दधे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रेति सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः
योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत सन्तोषमेष्यति स्वाहा स्वदायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा
एवमुक्त्वा हृदिस्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत्सन्तोषमेष्यति स्वाहा स्वदायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम् योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदिस्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य
सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्न जगत सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः। मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। पिता पराशरस्तस्य माता वै वत्सला प्रभोः। शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः। ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं। मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः। कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ। अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा। दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम्। एतत्ते कथितं सर्वं गजासुरवधाश्रितं। चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव
पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृष्ण जगत संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि
रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्न जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वै वत्सला प्रभोः शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान् मोक्षदा दक्ष सकामानां प्रकामदाम् एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय
गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्न जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः। मधुरः प्रकृतिस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। पिता पराशरस्तस्य माता वैवत्सला प्रभोः। शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः। ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं। मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदि स्थोऽसौ गणेशोऽन्तर्ददे ततः। कृतवन्तौ महाभागौ तथा दक्षसुयोगिनौ। अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा। दर्शनान्मोक्षदा दक्ष सकामानां प्रकामदाम्। एतत्ते कथितं सर्वं गजासुरवधाश्रितं। चरितं गणनाथस्य सर्वपापहरं शुभं। यः शृणोति नरो भक्त्या पठेद्वातु प्रजापते। तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति।